वीरभद्र महादेवाय नमः। ललाटे ओम गुर्जय नमः। नासांसे ओम षण्मुखाय नमः। नासापटे ओम कमलस्तोत्राभ्य नमः। नेत्रे ओम शशिभास्कराभ्य नमः। दन्तेषु ओम वायवे नमः। कर्णयो ओम अश्विनीकुमाराभ्य नमः। जिह्वया ओम वरुणाय नमः। हुंकारे ओम सरस्वती नमः। गण्डं मासोक्षभ्य नमः। उष्ठ्यं सन्ध्याद्वयभ्य नमः। ग्रीवायां ओम इन्द्राय नमः। गणकम्बले रक्षभ्य नमः। उदस्यं सभ्यभ्य नमः। जङ्घुलिं धर्माय नमः। पूर्वभ्यं गन्धर्वेभ्य नमः। पुराग्रे सम्पर्णगभ्य नमः। पूर्वर्ष्यं अप्सर्गणभ्य नमः। पुष्यं एकादश रुद्रेभ्य नमः। सर्वसन्देशं वसभ्य नमः। शोणितदेवं वसभ्य नमः। पुच्छं समाय नमः। अभगत्य समुदासदित्यभ्य नमः। केशेशं सूर्योदयभ्यो नमः। गोमूत्रं गङ्गाय नमः। गोमयं कमलाय नमः। क्षीरं सरस्वती नमः। दध्नां नर्मदाय नमः। घृतें बह्नाय नमः। रोमेषु ॐ त्रयत्रिंशत्कोटिदेवेभ्यो नमः। उदरं पृथिव्यै नमः। स्तने सन्तसागरेभ्यो नमः। सर्वशरीरे ॐ कामधेनवे नमः। देवता जातरुद्राणां शङ्करसुधाप्रियां धीरूपेण सा देवे सर्वपापं व्यपोहतु। गोमाता सर्वज्ञा सकल गुणा सर्वत्र तिष्ठते। शिवभयं सर्वसिद्धि भवति सकलं सर्वकामां सलोकानां समस्त रोमुकुटेषु वसतिश्चरितया सर्वसिद्धि प्रदाते। तस्मादातो माता सर्व पूजते च ध्यायेत्। दिनमे पद्यमनव परिशस्रः एषः वस्त्रमनमः गन्धमनमः सिन्दूरं नमः। कज्जल अलङ्कारं समर्पयामि। घण्टाचामरं समर्पयामि। पुष्पाणा पुष्पमाला समर्पयामि। धूपस्वाहा दीपस्वाहा धेनवेश गोग्रासं निवेदयामि। सुरभि वैष्णवी माता नित्यं विष्णुपदे स्थिता। ग्रास गृह्णन्तु साधेनो जस्ते त्रैलोक्य वासेने। धेनवेश ग्रासं निवेदयामि। पुष्पाञ्जलि। ओ नमो गोविन्ददेभ्यो सौरभ्यभ्येव च नमो ब्रह्म सदाभ्यश्च पवित्राभ्यो नमो नमः। जया सर्वविदं व्यक्तं जगत्स्थावरजङ्गमं तां धेनुं शिरसा च वन्दे भूत भवस्य मातरं। धेनवि पुष्पाञ्जलिं समर्पयामि। अथ प्रदक्षिणं कुर्यात्। ॐ श्रीरामते धनुते पुत्रस्य पुष्पा रुदसे नमः। लक्ष्मीजालकबालं धेनुगुणसंगतिदां भूत। Thank.